धन्या धन्या गतिरिह गिरां देवि कामाक्षि कामे निन्द्यां भिन्द्यात् सपदि जडितां कल्मषादुन्मिषन्ती साध्वी माध्वी रसमधुरता भञ्जिनी मञ्जुरी तिर्वाणी व्रीणि झटिति वृणतात् स्पर्धुनी स्पर्धिनी माम् यस्या वाटी हृदयकमलं कौसुमी योगभाजां यस्याः पीठी सततशिशिरासीकरैर्माकरन्दैः यस्याः पेटी श्रुतिपरिचलन्मौलिरत्नस्य काची सा मे सोमाभरणमहिषी साधयेत्काङ्क्षितानि एका माता सकलजगतामेयुषी ध्यानमुद्राम् एकां राधेश्वरचरणयोरेकतानासमिन्धे ताटङ्कोद्यन्मणिगणरुचा ताम्रकर्णप्रदेशा तारुण्यश्रीस्तबकितरुचा तापसी कापि बाला दन्तादन्तिप्रकटनकरी दन्तिभिर्मन्दयानैर्मन्दाराणां मदपरिणतिं मथ्नति मन्दहासैः अंकूराभ्यां मनसि जतरोरङ्कितोरः कुचाभ्याम् अन्तः काञ्ची स्फुरति जगतामादिमा कापि माता त्र्यम्बककुटुम्बिनीं त्रिपुरसुन्दरीमिन्दिरां पुलिन्दपतिसुन्दरीं त्रिपुरभैरवीं भारतीं मतङ्गकुलनायिकां महिषमर्दिनीं मातृकां भणन्ति विबुधोत्तमा विहृतिमेव कामाक्षि ते।